सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन महाधनिकः बदरी-केदारनाथादिदर्शनार्थं गतवान्। तीर्थक्षेत्राणां दर्शनात् तदीयं मनः परिशुद्धं जातम् आसीत्। यात्रावसरे कस्मिंश्चित् तीर्थक्षेत्रे सः काञ्चित् बालिकाम् अपश्यत्। सा बालिका तम् उपसर्प्य अवदत्, महोदय, 1 रूप्यकं दीयताम् इति। सः धनिकः अचिन्तयत्, एषा बालिका 1 रूप्यकं याचति। 1 रूप्यकेण अद्यत्वे किं वा प्राप्येत? एषा कानिचन दिनानि सन्तोषेण भोजनं करोतु नाम इति। भिक्षुकेभ्यः दानाय सङ्गृहीतानि बहूनि नाणकानि तस्य कोशे आसन् एव। ये यात्रार्थं निर्गच्छन्ति ते एवं नाणकानि सङ्गृह्य एव गच्छन्ति। सः कोशात् निष्कास्य अञ्जलिमितानि नाणकानि तस्यै बालिकायै दत्तवान्। एतावन्ति नाणकानि प्राप्य सा बालिका नितरां सन्तुष्टा। तस्याः नेत्रे विस्फारिते जाते। क्षणानन्तरं तस्याः सः सन्तोषः विलुप्तः। सा परितः दृष्टिं प्रसारितवती। अनतिदूरे केचन निर्धनबालिकाः क्रीडन्तः आसन्। सा तेषां दिशि गतवती। एकैकस्मै अपि बालकाय तया एकैकं नाणकं दत्तं। तथापि कानिचन नाणकानि शिष्टानि। तत्रत्यानां बालकानां द्वारा तेषां सुहृदः अपि तया आनायिताः। तेभ्यः अपि नाणकानि वितीर्णानि। अन्ते 1 एव नाणकं तस्याः हस्ते अवशिष्टम्। महत्या सन्तृप्त्या सा ततः निर्गतवती। दूरतः एतत् सर्वं पश्यन् सः धनिकः तस्याः उदारतां निःस्पृहतां च दृष्ट्वा महत् आश्चर्यं प्राप्नोत्।